శ్రీ హనుమత్ పంచచామరం. నమోऽस्तु ते హనుమతే దయావతే మనోగతే సువర్ణపర్వతాకృతే నభస్వతః సుతాయతే న చాంచనేయతే సమో జగత్రయే మహామతే పరాక్రమే వచక్రమే సమస్తసిద్ధి సంక్రమే రవిం గ్రసిష్ణురుత్పతన్ ఫలేచ్ఛయా శిశుర్భవాన్ रवेर्गृहीतवानहो समस्तवेदशास्त्रकं भवन्मनोज्ञभाषणं बभूव कर्णभूषणं रघुत्तमस्य मानसाम्बुजस्य पूर्णतोषणं धरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतां समस्तलोकविश्रुतां विलङ्घ्य वारिधिं जवात् विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्कया समं विलोक्य मातरं कृशां दशाननस्य तद्वने भवानभाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालसूचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समुह्य चौषधिप्रभं भवान् रक्ष लक्ष्मणं भयावहे महावहे महोपकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यत स्वयं विभुः भवांस यत्र यत्र तत् शृणोति रामकीर्तनं करोति तत्र तत्र भोः सबाष्पमस्तकाञ्जलिं प्रदेहि मेञ्जनासुत त्वदीय भक्तिवैभवं विदेहि मे निरञ्जनं च रामदासदासताम् अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुक्षमौक्तिकस्रजं ददौ दरात्मजा मुदा भवन्तमालिलिङ्गयद्रघुत्तम स्वयं वदन् इदं हि मे हनुमतः प्रदेय सर्वमित्यहो विदेहराजनन्दिनी मनोहरे वरे परे विदेहमुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद्यथा मयि प्रभोः तथा निवेदयस्व मदृशां दशाननान्तके इदं च पञ्चचामरं गृहाणदास कल्पितं समीरणात्मसम्भव प्रमोदमानचेतसा रिपून् षडान्तरान् विनाशयाशु दुर्दमान् पुनर्भवाक्यकर्दमात् विमुच्य पाहि माम् इति श्री हनुमत् पंचचामर स्तोत्रं सम्पूर्णम्।